ॐ श्री गुरुभ्यो नमः हरि ओम। गणपति अथर्वशीर्षोपनिषद श्री गणेश अथर्वशीर्षम। ॐ भद्रं कर्णे विश्रृणुवाम देवाः, भद्रं पश्येमाक्षवीर्ययत्राः, स्थिरैरङ्गैस्तस्तु वागंशस्तनूभिः, व्यसेम देवहितैजदायुः, स्वस्ति न इन्द्रो वृद्वसवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्ताक्ष्रुवरिष्ठनेमी, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपतये, त्वामेव प्रत्यक्षं तत्त्वमसि, त्वामेव केवलं कर्तासि, त्वामेव केवलं धर्तासि, त्वामेव केवलं हर्तासि, त्वामेव सर्वं खल्विदं ब्रह्मासि, त्वां साक्षात् आत्मासि नित्यम्। ऋतं वच्मि, सत्यं वच्मि, अभत्वं माम् अभभक्तारम्, अभश्रोतारम्, अभदातारम्, अभधातारम्, अभानुचानमवशिष्यम्, अभपश्चात्तात्, अभपुरस्तात्, अभोत्तरात्तात्, अभदक्षिणात्तात्, अभचोर्धात्तात्, अभाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वां वाङ्मयस्त्वं चिन्मयः, त्वं आनन्दमयः, त्वं ब्रह्ममयः, त्वं सच्चिदानन्दद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वां ज्ञानमयः विज्ञानमयोऽसि, सर्वं इव जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्त्वातिष्ठति, सर्वं जगदिदं तैलयमिष्वति, सर्वं जगदिदं तै प्रत्येति, त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यम्, त्वं शक्तित्रयात्मकः, त्वां योगीनुधायन्ति नित्यम्, त्वं ब्रह्मा, त्वं विष्णु, तं रुद्र, तं इन्द्र, तं अग्नि, त्वं वायु, त्वं सूर्यास्त्वं चन्द्रमास्तं ब्रह्मा भूर्भुवस्वरोम्। गणादिं पूर्वमूर्चार्य वर्णादीं तदनन्तरं
अनुस्वार परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत् तव मनुष्यरूपं घकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगंहितासन्दे सैषा गणेशविद्या गणकर्षि निर्वितगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ शान्ते शान्ते शान्तेः हरिः ॐ तत्सत्।